बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिम् देवानां च ऋषीणां च गुरुकाञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिम् देवानां च ऋषीणां च गुरुकाञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिम् देवानां च ऋषीणां च गुरुकाञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिम् देवानां च ऋषीणां च गुरुकाञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं नमामि बृहस्पतिम् देवानां च ऋषीणां च गुरुकाञ्चनसन्निभम् बुद्धिभूतं त्रिलोकेशं नमामि बुद्धिभूतं त्रिलोकेशं